अथ रात्रिसूक्तम्। ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोर्तुलां तेजसः प्रभु। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वमेव षट्कारा स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वेत धार्यते विश्वं त्वेत सृज्यते त्वेत पाल्यते देवी त्वमश्चन्ते च सर्वदा। विसृष्टौ सृष्टरूपा त्वं स्थितरूपा च पालने तथा संहृतरूपान्ते जगतो जगन्मये। महाविद्या महामाया महामेघा महास्मृति महामोहा च भवति महादेवी महासुरी। प्रकृतस्तव्यं च सर्वस्य गुणत्र विभावनी कालरात्रिर्महारात्रि मोहरात्रिश्च दारुणा। त्वं श्री अस्तमेश्वरी त्वं ह्स्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्ट अस्तास्तुष्टि शांति शांतिरेव च। खंगनी शूलनी घोड़ा गदनी चक्रनी शंखनी चापनी मानभूषणी परिघा उधा सौम्या सोमतरा शेष सौम्य भय स्तुति सुंदरी। परापराणां परमा त्वमेव परमेश्वरी यच्किंचित् कचिदस्य सदस्य द्वाखलात्मके तस्य सर्वस्या शक्ति सा त्वं किं स्तुयते तदा। या तुभ्या जगत अष्टा जगत पाटति ओ जगत सोऽपि निद्रावशं नित्यः कस्मां स्तुयत महेश्वरा। विष्णु शरीर ग्रहण महमीशान एव च कारितास्ते तो कः स्तुतुं शक्तिमान भवेत्। सा त्वमित्थं प्रभावै सोहिरुदार देव संस्तुता मोहयेतो दुराधर्षा बसरो मधकैटवो प्रबोधं च जगत्स्वामी नेतां चीतो लघु बोधस्य कृतामस हन्तु मे तो महासुरौ।